गं गणपतये नमः। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्री दुर्गा सप्तशती पारायणम्। ओम नमः परमात्मने श्रीपुराणपुरुषोत्तमस्य श्रीविष्णोराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणो द्वितीयपरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमचरणे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तान्तर्गतब्रह्मावर्तैकदेशे पुण्यप्रदेशे नामसंवत्सरे अयने मासे पक्षे तिथौ वासरान्वितायां नक्षत्रे राशिस्थिते भास्करे अस्माकं सर्वेषां सहकुटुम्बानां क्षेमस्थैर्य विजय वीर्यायुरारोग्यैश्वर्याद्यभिवृद्ध्यर्थं समस्त मंगलावाप्त्यर्थं आदित्यादिनवग्रहदोष पीडापरिहारार्थं धर्मार्थ काममोक्ष चतुर्विध पुण्यपुरुषार्थ सिद्ध्यर्थं च श्रीमहाकाली महालक्ष्मी महासरस्वती देवताप्रीत्यर्थं चण्डी सप्तशती पाठाख्यं कर्म करिष्ये। तदंगत्वेन कवच अर्गला कीलक पठनम् आद्यन्तयोरष्टोत्तरशतसंख्यनवार्न जपपूर्वकं क्रमेण रात्रिसूक्त देवी सूक्त पठनम् अन्ते रहस्यत्रय पठनं शापोद्धारादिकं च करिष्ये। भो दीप देवीरूपस्त्वं कर्म साक्षी ह्यविघ्नकृत्। यावत् कर्म समाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। ओम नमः पिशाचनिकरंकिनी त्रिशूलखड्गहस्ते सिंहारूढे यह्येहि आगच्छ आगच्छ इमां पूजां गृह्ण गृह्ण स्वाहा। श्री सप्तशती सरस्वत्यै नमः आवाहयामि। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम्। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा। ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा। कवचम्। अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषि अनुष्टुप् छन्दः। चामुण्डा देवता अंगन्या सोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गकवचस्तोत्रजपे विनियोगः। ओम नमश्चण्डिकायै। मार्कण्डेय उवाच। ओम यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्ट महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता। उक्तान्येत्यानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ता शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि। यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धि प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान्न संशय।
प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरस्पर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधम् खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शानुज्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवी दुष्ट्रेक्ष्ये शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी उदीच्यां पातु कौबेरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेदधस्ताद्वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेदु मां मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यंघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी स्कन्धयोः खड्गिनी रक्षेद्बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तथा नखां चूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनश्शोकविनाशिनी हृदये ललितादेवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेद्गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्थलवासिनी नखान् दंष्ट्राकराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौमारी त्वचं वागीश्वरी तथा रक्तमज्जा वसामांसान्यस्तिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहङ्कारं मनो बुद्धिं रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यानं समानोदानमेव च वज्रहस्ता च मे रक्षेत् प्राणकल्पं च शोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी
गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेयं मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकार्मिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजिता त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवीकला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतं साग्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूताविस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः केचराश्वैव जलजाश्चोपदेशिकाः सहजा कुलजा माला शाकिनी डाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजोवृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपे तृप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः लभते परमं रूपं शिवेन सह मोदते इति वाराहपुराणे हरिहरब्रह्मविरचितं देव्याः कवचम् अर्गलास्तोत्रम् अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णु ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बाप्रीतये सप्तशतीपाठाङ्ग अर्गलास्तोत्र जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते मधुकैटभविद्रावि विधातृवरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशविधात्री वरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवदे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्चयन्तिह भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि देवी परं सुखम् रूपं देहि जयं देहि यशो देहि द्विषो जहि
విదేహి ద్విషతాం నాశం విదేహి బలముచ్చకై. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. విదేహి దేవి కళ్యాణం విదేహి పరమాం శ్రియం. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. విద్యావంతం యశస్వంతం లక్ష్మీవంతం జనం కురు. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. ప్రచండ దైత్యదర్పగ్నే చండికే ప్రణతాయ మే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. చతుర్భుజే చతుర్వక్త్ర సంస్తుతే పరమేశ్వరి. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. కృష్ణేన సంస్తుతే దేవి శశ్వద్భక్త్యా త్వమంబికే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. హిమాచలసుతానాథ సంస్తుతే పరమేశ్వరి. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. సురాసురశిరోరత్న నిఘృష్టచరణేంబికే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. ఇంద్రాణీపతి సద్భావ పూజితే పరమేశ్వరి. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. దేవి భక్త జనోద్దామదత్తా నందోదయేంబికే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. పుత్రాన్ దేహి ధనం దేహి సర్వకామాంశ్చ దేహి మే. రూపం దేహి జయం దేహి యశో దేహి ద్విషో జహి. పత్నీం మనోరమాం దేహి మనోవృత్తానుసారిణీం. తారిణీం దుర్గ సంసార సాగరస్య కులోద్భవాం. ఇదం స్తోత్రం పఠిత్వా తు మహాస్తోత్రం పఠేన్నరః స తు సప్తశతీ సంఖ్యావరమాప్నోతి సంపదాం. ఇతి మార్కండేయ పురాణే అర్గలాస్తోత్రం సంపూర్ణం. కీలకం. అస్య శ్రీకీలకమంత్రస్య శివ ఋషిః అనుష్టుప్ ఛందః. శ్రీమహాసరస్వతీ దేవతా శ్రీజగదంబా ప్రీత్యర్థం సప్తశతీ పాఠాంగ కీలకస్తోత్రజపే వినియోగః. ఓం నమశ్చండికాయై. మార్కండేయ ఉవాచ. విశుద్ధజ్ఞానదేహాయ త్రివేదీ దివ్యచక్షుషే శ్రేయః ప్రాప్తినిమిత్తాయ నమః సోమార్ధధారిణే. సర్వమేతద్విజానీయాన్మంత్రాణామభి కీలకం. సోపి క్షేమమవాప్నోతి సతతం జాప్య తత్పరః. సిద్ధ్యం త్యుచ్చాటనాదీని వస్తూని సకలాన్యపి. ఏతేన స్తువతాం దేవీం స్తోత్రవృందేన భక్తితః. న మంత్రో నౌషధం తత్ర న కించిదపి విద్యతే. వినా జాప్యేన సిద్ధ్యేత సర్వముచ్చాటనాదికం. సమగ్రాణ్యపి సిద్ధ్యంతి లోకశంకామిమాం హరః. కృత్వా నిమంత్రయామాస సర్వమేవమిదం శుభం. స్తోత్రం వై చండికాయాస్తు తచ్చ గుప్తం చకార సః. సమాప్నోతి సుపుణ్యేన తాం యథావన్నియంత్రణాం. సోపి క్షేమమవాప్నోతి సర్వమేవం న సంశయః. కృష్ణాయాం వా చతుర్దశ్యామష్టమ్యాం వా సమాహితః. దదాతి ప్రతిగృహ్ణాతి నాణ్యతైషా ప్రసీదతి. ఇత్థం రూపేణ కీలేన మహాదేవేన కీలితం. యో నిష్కీలాం విధాయైనాం నిత్యం జపతి సుస్ఫుటం. స సిద్ధ స గణ సోపి గంధర్వో జాయతే నరః. న చైవాప్యటతస్తస్య భయం క్వాపి హి జాయతే. నాపమృత్యువశం యాతి మృతో మోక్షమవాప్నుయాత్. జ్ఞాత్వా ప్రారభ్య కుర్వీత హ్యకుర్వాణో వినశ్యతి. తతో జ్ఞాత్వైవ సంపన్నమిదం ప్రారభ్యతే బుధై. సౌభాగ్యాది చ యత్కించిదృశ్యతే లలనాజనే. తత్సర్వం తత్ప్రసాదేన తేన జాప్యమిదం శుభం. శనైస్తు జప్యమానేస్మిన్ స్తోత్రే సంపత్తిరుచ్ఛకైః. భవత్యేవ సమగ్రాపి తతః ప్రారభ్యమేవ తత్. ఐశ్వర్యం యత్ప్రసాదేన సౌభాగ్యారోగ్య సంపదః. శత్రుహాని పరో మోక్షః. స్తూయతే సా న కిం జనై. ఇతి శ్రీ భగవత్యాః కీలక స్తోత్రం సమాప్తం. ఋగ్వేదోక్తం. రాత్రి సూక్తం.
सूक्तम्। ॐ रात्रि व्यख्यदायति पुरुत्रा देव्यक्षभिः विश्वा आदि श्रियोदिता ओर्वप्रा अमर्त्या निवतो देव्युद्वतः ज्योतिषा बाधते तमः निरु स्वसारमस्कृतोषसं देव्यायति अपेदु हासते तमः सा नो अद्य यस्या वयं नीते यामन्न विक्ष्महि वृक्षेण वसतिं वया नि ग्रामासो अविक्षत नि पद्वन्तो नि पक्षिणः नि श्येनासश्चिदर्तिनः यावया वृक्यं वृकं यवयस्तेन मूर्म्ये अथा न सुतरा भव उपमापेपिषत्तमः कृष्णं व्यक्तमस्तिता उषरुणेव यातय उपते गा इवाकरं वृणीष्व दुहितर्दिवः रात्रिस्तोमं न जिगुष्ये इति ऋग्वेदोक्तं रात्रिसूक्तं सम्पूर्णम्। तन्त्रोक्तरात्रिसूक्तं चरित्रत्रयन्यासः। प्रथममध्यमोत्तमचरित्राणां ब्रह्मविष्णुरुद्रा ऋषयः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः गायत्र्युष्णिगनुष्टुप् छन्दांसि नन्दा शाकम्भरी भीमा शक्तयः रक्तदन्तिका दुर्गा भ्रामर्यो बीजानि अग्निवायु सूर्यास्तत्त्वानि ऋग्यजुस्सामवेदाध्यानानि सकलकामना सिद्धये श्रीमहाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थं जपे विनियोगः। करन्यासः खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाणभुशुण्डी परिघायुधा अंगुष्ठाभ्यां नमः। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापज्यानिस्वनेन च तर्जनीभ्यां नमः। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी मध्यमाभ्यां नमः। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तै रक्षास्मांस्तथा भुवम् अनामिकाभ्यां नमः। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तुते। करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः खड्गिनी हृदयाय नमः। शूलेन शिरसे स्वाहा। प्राच्यं शिखायै वषट् सौम्यानि। कवचाय हुं खड्गशूला। नेत्रत्रयाय वौषट् सर्वस्वरूपे। अस्त्राय फट्। ध्यानं विद्युद्दाम समप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद्हस्ताभिरासेवितां हस्तैश्चक्रगदासिखेटविशिखांश्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। नवार्णविधिः नवार्णमन्त्र। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ॐ अस्य श्रीनवार्णमन्त्रस्य ब्रह्मविष्णुरुद्रा ऋषयः गायत्र्युष्णिगनुष्टुप् छन्दांसि श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः। ऐं बीजं ह्रीं शक्तिः क्लीं कीलकं श्रीमहाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थं जपे विनियोगः। ऋष्यादिन्यासः ब्रह्मविष्णुरुद्रऋषिभ्यो नमः। शिरसि गायत्र्युष्णिगनुष्टुप् छन्दोभ्यो नमः। मुखे महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः। हृदि ऐं बीजाय नमः। गुह्ये ह्रीं शक्तये नमः। पादयो ह्लीं कीलकाय नमः। नाभौ करन्यास। ॐ ऐं अंगुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ क्लीं मध्यमाभ्यां नमः। ॐ चामुण्डायै अनामिकाभ्यां नमः।
ॐ विच्चे कनिष्ठिकाभ्यां नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे करतल करपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ ऐं हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ क्लीं शिखायै वषट्। ॐ चामुण्डायै कवचाय हुं। ॐ विच्चे नेत्रत्रयाय वौषट्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे अस्त्राय फट्। अक्षरन्यासः। ॐ ऐं नमः शिखायाम्। ॐ ह्रीं नमः दक्षिणनेत्रे। ॐ क्लीं नमः वामनेत्रे। ॐ चां नमः दक्षिणकर्णे। ॐ मुं नमः वामकर्णे। ॐ डां नमः दक्षिणनासापुटे। ॐ यैं नमः वामनासापुटे। ॐ वीं नमः मुखे। ॐ छें नमः गुह्ये। दिग्न्यासः। ॐ ऐं प्राच्यै नमः। ॐ ऐं आग्नेयै नमः। ॐ ह्रीं दक्षिणायै नमः। ॐ ह्रीं नैऋत्यै नमः। ॐ क्लीं प्रतीच्यै नमः। ॐ क्लीं वायव्यै नमः। ॐ चामुण्डायै उदीच्यै नमः। ॐ चामुण्डायै ईशान्यै नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ऊर्ध्वायै नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे भूम्यै नमः। ध्यानम्। मातर्मे मधुकैट भोग्रमहिष प्राणापहारोद्यमे हेलानिर्जितधूम्रलोचनवधे हे चण्डमुण्डार्दिनि। निःशेषीकृतरक्तबीजदनुजे निक्के निशुम्भापहे शुम्भध्वंसिनि संहराशु दुरितं दुर्गे नमस्तेऽम्बिके। या देवी मधुकैटभप्रमथिनि। या माहिषोन्मूलिनी। या धूम्रेक्षणचण्डमुण्डशमनी। या रक्तबीजाशनी। या शुम्भादिनिशुम्भदैत्यदमनी। या सिद्धलक्ष्मी परा सा चण्डी नवकोटिशक्तिसहिता मां पातु विश्वेश्वरी। जपसमर्पणम्। गुह्यातिगुप्तगोप्त्री त्वं गृहाणास्मत्कृतं जपम्। सिद्धिर्भवतु मे देवि त्वत्प्रसादान्महेश्वरि। इति दुर्गा सप्तशती। पारायणम्। कवचम्। अर्गलास्तोत्रम्। कीलकम्। नवार्णविधि। सम्पूर्णम्।